श्री शिवषडक्षरस्तोत्रम्। रुद्राय माले। ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः। नमन्ति ऋषयो देवा नमन्त्यप्सरसां गणाः नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। यत्र यत्र स्थितो देवाः सर्वव्यापी महेश्वरः ये गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्रीमच्छङ्कराचार्यकृतम्। ओङ्कारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मादोङ्काराय नमो नमः। ॐ नमन्ति मुनयः सर्वे नमन्त्यप्सरसां गणाः नराणामादिदेवाय नकाराय नमो नमः। ॐ महत्तत्त्वं महादेवप्रियं ज्ञानप्रदं परं महापापहरं तस्मान्मकाराय नमो नमः। ॐ शिवं शान्तं शिवाकारं शिवानुग्रहकारणं महापापहरं तस्माच्छिकाराय नमो नमः। ॐ वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं देवं वकाराय नमो नमः। ॐ यकारे संस्थितो देवो यकारं परमं शुभं यं नित्यं परमानन्दं यकाराय नमो नमः। यः क्षीराम्बुदीमन्थनोद्भवमहाहालाहलं भीकरं दृष्ट्वा तत्र पलायितात्सुरगणान्नारायणादीन् तदा सम्पीत्वा परिपालयज्जगदिदं विश्वाधिकं शङ्करं सेव्यो नः सकलापदां परिहरन् कैलासवासी विभुः। षडक्षरमिदं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति ह्यपमृत्युभयं कुतः। यत्कृत्यं तन्न कृतं यदकृत्यं कृत्यवत्तदाचरितम् उभयो प्रायश्चित्तं शिव तव नामाक्षरद्वयोच्चरितं शिव शिवेति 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 वा भव भवेति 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 वा हर हरेति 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 वा भज मनः शिवमेव निरन्तरम्। इति श्रीमच्छङ्कराचार्यकृत शिवषडक्षरी स्तोत्रं सम्पूर्णम्।